च मे वृतं च मे रात्रयोः वृष्ट्यानुराद्रर्थं तवे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे कविश्च मे प्रवीत मे दित्यावाश्च मे दित्योहित मे पञ्चाश्च मे पञ्चाहित मे त्रिवत्सश्च मे त्रिवत्साश्च मे तुर्यावाश्च मे तुर्योहित मे पक्षाश्च मे पक्षोहित मे उक्षाश्च मे वशाश्च मे वृषभश्च मे देहश्च मे वृषाश्च मे देवश्च महान् यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् पानो यज्ञेन कल्पताम् ज्ञानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् विश्रोत्रं यज्ञेन कल्पताम् पुरो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकादश मे तिस्रश्च मे पञ्चदश मे सप्तदश मे नवदश मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशतिश्च मे त्रयस्त्रिंशतिश्च मे चतस्रश्च मे अष्टौ च मे द्वादश मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशतिश्च मे षट्त्रिंशतिश्च मे चत्वारिंशतिश्च मे चतुश्चत्वारिंशतिश्च मे अष्टाचत्वारिंशतिश्च मे द्वादश प्रथमश्च विदश्च कृतश्च सुवश्च मूर्धा यव्यश्चान्त्यायनश्चान्तश्च भुवनश्च भुवनश्चाधिपतिश्च विडादेवहोर्मनुर्यज्ञने बृहस्पतिरुत्तामदाने जगंसुषद्विश्वे देवाभिभूतवातः पृथिवीमातर्नामायुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमदें देवेभ्यो वाचम्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं वा देवा अवन्ति शोभायै पितरो ॐ शान्तिः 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 अमध्योत्रात्मने हृदयाय नमः दर्शपरमासत्त्वशिरसे स्वाहात्मने शिखायै भुजः निरूढकुशुतात्मने कवचाय ज्योतिष्ठोमात्मने नेत्रत्रयाय भूषण सर्वकृतात्मने अस्त्राय फटास्त्राय फट भूर्भुवस्वरं चिकिमोकः ध्यानम् ओमापातालनभक्तलां भुवनब्रह्माण्डमा विस्फुरज्योतिस्फाटिकं लिङ्गमूलिविरसत्पूर्णेन्दुवान्तामृतेः स्तोत्रात्मकमेकमीशमनिशं रुद्रानुवाकाञ्जनं ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्राभिषिञ्चेच्छिवं ब्रह्माण्डं व्याप्तदेहाभसितहिमृताभासमाना भुजङ्गैः कण्ठे कालाहकपर्दाकरितशशिकलाश्चण्डकोदण्डहस्ताः द्रक्षा रुद्राक्षभूषाः प्रणतभयहरा शाम्भवामूर्तिभेदाः रुद्राश्रे रुद्रसूक्तः प्रकटितविभवान् प्रयच्छन्तु सौख्यं शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं सच्चिदानन्दं सदाशिवमहं भजे ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवोम् ॐ शन्न इन्द्राग्ने भवतामवोभिः शन्न इन्द्रावृणारातः भूय समिन्द्रा सोमासुवेताय संयोशन्न इन्द्रापूषणावाचसातौ शन्नो भगश्चनः शंसो अस्तशन्नः पुरं धेशं संधरायाः शन्नः सत्यस्य स्वयमस्य संसशन्नो आर्यमापृधातो अस्तु शन्नो दाता शोधर्पानोऽस्तु शन्नो उरोचे भवतु स्वधाभिः शम्रोदसे बृहते शन्नो अद्रश्चन्नो देवानां सोमानि सन्तु शन्नो अत्यर्ज्योतिरनेकोऽस्तु शन्नो मित्रावरुणावश्युनाशम् शन्नः सुकृतानि सन्तु शन्नो शिरो अभिमानतवाताः शन्नो द्यावा पृथिवी पुरुहूतौषमन्तरिक्षं दृशयेनमस्तु शन्नो ओषधीर्वनिनो भवन्तु शन्नो रजसत्पतिरस्तु जिष्णुः शन्नो इन्द्रावृतभिर्देवो अस्तु शन्नादित्येभिर्वरुणसुशंसाः शन्नो रुद्रो रुद्रेभिर्जलाशः शन्नस्तुष्टाग्नाभिरिह शृणोतु शन्नः सोमोः भवतु ब्रह्मः शन्नो द्रावाणशमहन्तु यज्ञाः शन्नः सनूनामितयो भवन्तु शन्नः प्रस्वाश्वमस्तु वेदीः शन्नः सूर्यवृचक्षादेतु शन्नश्चतस्रः प्रतिशो भवन्तु शन्नः पर्वता ध्रुवयो भवन्तु शन्नः सिंहवशन्नः शन्नो अदितिर्भवतु वृतेभ्यः शन्नो भवन्तु मरुतस्वर्गाः शन्नो विष्णुशन्पूषामो अस्तु शन्नो भवित्रं संवस्तु वायुः शन्नो देवस्य वितात्रायमाणः शन्नो भवन्तु उषसो विभातिः शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्नः क्षेत्रसर्वस्तु शम्भुः शन्नो देवा विश्वदेवा भवन्तु शं सरस्वती सद्भिरस्तु शमभिषा दशमुरा दिशा दशन्नो दिव्याः पार्थिवाः शन्नो अप्याः
तन्नः सत्यः सर्वतयो भवं तजुर्नो अर्वं तजुर्सन्तो गावाः चन्नर्भवः सुकृतः सुहस्ता चन्नो भवन्तु पितरो हवेश चन्नो अज एकमा देवो त्वशन्नो हिरपत्न्याश्यं समुद्रः चन्नो अपानवा तेरुरुत्वशन्नः पृष्टिर्भवतु देवगोपा नित्यारुद्रावसवोरुषं तेदं ब्रह्म क्रियमाणन्दवीर्यः शृण्वन्तु नो दिव्याः पार्थिवो स्वगोजातावतये यज्ञाः सह ते देवानाः यज्ञाः नाम नोरचित्रा अमृताः तेनो संसामृगाय मध्ययूयं पाद स्वस्तिभिः सदा नः ॐ शान्तिः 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 ॐ हिरण्यवर्णामृणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यमिन्द्रियङ्गां शङ्कुरुषानहम् अश्वपूर्वामृतमध्यामस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमहादेवी जुषतां तां सोऽस्मितामिरण्यप्राकारामाद्राञ्जलं ते तृप्तां तर्पयं ते पद्मयस्थितां पद्मवर्णान्तां ह्योपह्वये श्रियं चन्द्रां प्रभासां यशसाचलं तें श्रीं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्णेन सतां प्रावृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिक्षोऽथ बिल्लः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्याः लक्ष्मीः उपयीतमन्देव सखः कीर्तिश्च मणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुद्धिपासावनां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतेन समृद्धं सर्वाङ्गरुणुतमेग्रहात् गन्धद्वारान्तराधर्षान्त्यपुष्टाङ्गरीषिणीम् ईश्वरेण सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममापूतिं वाचः सत्यमशीमहे पशूनानुतमन्नसमहि श्रीश्वेतायशः कर्दमेन प्रजा भूतामहि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्सृजं तस्निग्धानि चिक्रीतवसमे ग्रहे नितदेवे मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मी जातवेदो मात्रां यः करणीयष्टिं पिङ्गलानां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपदानिनीं तस्यां हिरण्यं प्रभूतङ्गवो दास्योश्वः निर्णयं पुरुषानहं यस्य ते प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्कं च श्रीकामः सततं जपेत श्रीवक्तः समायुष्यमारोग्यमाविधा शोभमानं हीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ शान्तिः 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 सहस्रशीर्षिते षोडचतुर्दशसूक्तस्य नारायण ऋषिः दृष्टुप परमपुरुषो देवता पुरुषसूक्ताभिषेके विनियोगः ॐ श्रीगुरुभ्यो नमः हरिः ॐ सहस्रशीर्षा पुरुषसहस्राक्ष सहस्रपाद भूमिं विश्वतोऽहमस्वाद्यतिष्ठद्दशां पुरुष एवेदमुदभयभूतं सभव्यं उदाहरणसंश्लेषः नोदनेन तिरोहते एतावाहं सर्वतोषायां सपूरुषः आलोकविश्वाः भूतारिद्रादिजान्तन्विने त्रिपादोर्धवैश्वभस्मानो सेहाभवत्पुनः ततो विश्वमुदाक्रामशासनानि अभे तस्माद्विरामकाय परिराजोऽधिपुरुषः जातोत्तरेतरपस्ताद्भूतभवः तत्पुरुषरामिषाः देवायुक्तमसंमत अहन्तो अस्याधीनाज्यं विष्णुभविः नैवेद्यं बर्हे दत्तं धनुर्धं दातमकृतः तेन देवालयन्दसाध्यानहयस्तये तस्माद्यज्ञात् सर्वभूतसंहतं पशूदाचक्रराजव्याहनारण्येन ग्राम्यास्तये तस्माद्यज्ञात् सर्वभूतसत्तानां पुरुषं